शिवाय मार्कण्डेयुवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम सहस्रशीर्ष पुरुषो वेङ्कटेश शिरोवतु प्राणेश प्राणनिलय प्राणं रक्षतु मे हरिः सहस्रशीर्ष पुरुषो वेङ्कटेश शिरोवतु प्राणेश प्राणनिलय प्राणान् रक्षतु मे हरिः आकाशरात् सुतानाद आत्मानं मे सदावतु देवदेवोत्तमोपाय देहं मे वेङ्कटेश्वरः आकाशरात् सुतानाद आत्मानं मे सदावतु देवदेवोत्तमोपाय देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयम् नाः प्रयच्छतु सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयम् नाः प्रयच्छतु यायतद्वज्रकवचमभेद्यम् वेङ्कटे स्थितुः श्यामप्रतः पटे नित्यं मृत्युं तार्ति निर्भयः यायतद्वज्रकवचमभेद्यम् वेङ्कटे स्थितुः श्यामं प्रतः पठे नित्यं मृत्युं तरति निर्भयः इति श्री वेङ्कटेश्वर वज्रकवच स्तोत्रं सम्पूर्णम् मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम सहस्रशीर्ष पुरुषो वेङ्कटेश शिरोवतु प्राणेश प्राणनिलय प्राणं रक्षतु मे हरिः सहस्रशीर्ष पुरुषो वेङ्कटेश शिरोवतु प्राणेश प्राणनिलय प्राणान् रक्षतु मे हरिः आकाशरात् सुतानाद आत्मानं मे सदावतु
देव देवोत्तमोपाय देहं मे वेंकटेश्वरः आकाशरात् सुतानाद आत्मानामे सदावतु देव देवोत्तमोपाय देहं मे वेंकटेश्वरः सर्वत्र सर्वकालेषु मंगाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयम् नाः प्रयच्छतु सर्वत्र सर्वकालेषु मंगाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयम् नाः प्रयच्छतु यायतद्वज्रकवचमभेद्यं वेंकटे स्थितुः श्याम प्रतः पटे नित्यं मृत्युं तार्ति निर्भयः यायतद्वज्रकवचमभेद्यं वेंकटे स्थितुः श्यामं प्रतः पठे नित्यं मृत्युं तरति निर्भयः इति श्री वेंकटेश्वर वज्रकवच स्तोत्रं संपूर्णम् मार्कण्डेयोवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेंकटेशाख्यां तदेव कवचं मम नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेंकटेशाख्यां तदेव कवचं मम सहस्रशीर्ष पुरुषो वेंकटेश शिरोवतु प्राणेश प्राणनिलय प्राणं रक्षतु मे हरिः सहस्रशीर्ष पुरुषो वेंकटेश शिरोवतु प्राणेश प्राणनिलय प्राणान् रक्षतु मे हरिः आकाशरात् सुतानाद आत्मानं मे सदावतु देव देवोत्तमोपाय देहं मे वेंकटेश्वरः आकाशरात् सुतानाद आत्मानामे सदावतु देव देवोत्तमोपाय देहं मे वेंकटेश्वरः सर्वत्र सर्वकालेषु मंगाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयम् नाः प्रयच्छतु सर्वत्र सर्वकालेषु मंगाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयम् नाः प्रयच्छतु यायतद्वज्रकवचमभेद्यं वेंकटे स्थितुः श्याम प्रतः पटे नित्यं मृत्युं तार्ति निर्भयः यायतद्वज्रकवचमभेद्यं वेंकटे स्थितुः श्यामं प्रतः पठे नित्यं मृत्युं तरति निर्भयः इति
श्री वेंकटेश्वर वज्र कवच स्तोत्रम् संपूर्णम्। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेंकटेशाख्यां तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेंकटेशाख्यां तदेव कवचं मम। सहस्रशीर्ष पुरुषो वेंकटेश शिरोवतु प्राणेश प्राणनिलय प्राणं रक्षतु मे हरिः। सहस्रशीर्ष पुरुषो वेंकटेश शिरोवतु प्राणेश प्राणनिलय प्राणान् रक्षतु मे हरिः। आकाशरात् सुतानाद आत्मानं मे सदावतु देवदेवोत्तमोपाय देहं मे वेंकटेश्वरः। आकाशरात् सुतानाद आत्मानं मे सदावतु देवदेवोत्तमोपाय देहं मे वेंकटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयम् नाः प्रयच्छतु। सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयम् नाः प्रयच्छतु। यायतद्वज्रकवचमभेद्यम् वेंकटे स्थितुः श्याम प्रतः पटे नित्यं मृत्युं तार्ति निर्भयः। यायतद्वज्रकवचमभेद्यम् वेंकटे स्थितुः श्यामं प्रतः पटे नित्यं मृत्युं तरति निर्भयः। इति श्री वेंकटेश्वर वज्र कवच स्तोत्रम् संपूर्णम्। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेंकटेशाख्यां तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेंकटेशाख्यां तदेव कवचं मम। सहस्रशीर्ष पुरुषो वेंकटेश शिरोवतु प्राणेश प्राणनिलय प्राणं रक्षतु मे हरिः। सहस्रशीर्ष पुरुषो वेंकटेश शिरोवतु प्राणेश प्राणनिलय प्राणान् रक्षतु मे हरिः। आकाशरात् सुतानाद
आत्मानं मे सदावतु। देवदेवोत्तमो पायद्देहं मे वेंकटेश्वरः। आकाशरात् सुतानाद आत्मानं मे सदावतु। देवदेवोत्तमो पायद्देहं मे वेंकटेश्वरः। सर्वत्र सर्वकालेषु मंगाम्बाजनीश्वरः। पालयन् मां सदा कर्म साफलयम् नाः प्रयच्छतु। सर्वत्र सर्वकालेषु मंगाम्बाजनीश्वरः। पालयन् मां सदा कर्म साफलयम् नाः प्रयच्छतु। यायतद्वज्रकवचमभेद्यं वेंकटे स्थितुः श्याम प्रतः। पटे नित्यं मृत्युं तार्ति निर्भयः। यायतद्वज्रकवचमभेद्यं वेंकटे स्थितुः श्यामं प्रतः। पठे नित्यं मृत्युं तरति निर्भयः। इति श्री वेंकटेश्वर वज्रकवच स्तोत्रं संपूर्णम्। मार्कण्डेयोवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेंकटेशाख्यां तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेंकटेशाख्यां तदेव कवचं मम। सहस्रशीर्ष पुरुषो वेंकटेश शिरोवतु। प्राणेश प्राणनिलय प्राणं रक्षतु मे हरिः। सहस्रशीर्ष पुरुषो वेंकटेश शिरोवतु। प्राणेश प्राणनिलय प्राणान् रक्षतु मे हरिः। आकाशरात् सुतानाद आत्मानं मे सदावतु। देवदेवोत्तमो पायद्देहं मे वेंकटेश्वरः। आकाशरात् सुतानाद आत्मानं मे सदावतु। देवदेवोत्तमो पायद्देहं मे वेंकटेश्वरः। सर्वत्र सर्वकालेषु मंगाम्बाजनीश्वरः। पालयन् मां सदा कर्म साफलयम् नाः प्रयच्छतु। सर्वत्र सर्वकालेषु मंगाम्बाजनीश्वरः। पालयन् मां सदा कर्म साफलयम् नाः प्रयच्छतु। यायतद्वज्रकवचमभेद्यं वेंकटे स्थितुः श्याम प्रतः। पटे नित्यं मृत्युं तार्ति निर्भयः। यायतद्वज्रकवचमभेद्यं वेंकटे स्थितुः श्यामं प्रतः। पठे नित्यं मृत्युं तरति निर्भयः।
कृपया। इति श्री वेंकटेश्वर वज्र कवच स्तोत्रम् संपूर्णम्। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम। सहस्रशीर्ष पुरुषो वेङ्कटेश शिरोवतु प्राणेश प्राणनिलय प्राणं रक्षतु मे हरिः। सहस्रशीर्ष पुरुषो वेङ्कटेश शिरोवतु प्राणेश प्राणनिलय प्राणान् रक्षतु मे हरिः। आकाशरात् सुतानाद आत्मानं मे सदावतु देवदेवोत्तमोपाय देहं मे वेङ्कटेश्वरः। आकाशरात् सुतानाद आत्मानं मे सदावतु देवदेवोत्तमोपाय देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयं नाः प्रयच्छतु। सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयं नाः प्रयच्छतु। यायतद्वज्रकवचमभेद्यं वेङ्कटे स्थितुः श्यामप्रतः पटेन्नित्यं मृत्युं तार्ति निर्भयः। यायतद्वज्रकवचमभेद्यं वेङ्कटे स्थितुः श्यामं प्रतः पठे नित्यं मृत्युं तरति निर्भयः। इति श्री वेङ्कटेश्वर वज्रकवच स्तोत्रं संपूर्णम्। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम। सहस्रशीर्ष पुरुषो वेङ्कटेश शिरोवतु प्राणेश प्राणनिलय प्राणं रक्षतु मे हरिः। सहस्रशीर्ष पुरुषो वेङ्कटेश शिरोवतु प्राणेश प्राणनिलय प्राणान् रक्षतु मे हरिः।
आकाशरात् सुतानाध आत्मानं मे सदावतु। देवदेवोत्तमोपाय देहं मे वेंकटेश्वरः। आकाशरात् सुतानाध आत्मानं मे सदावतु। देवदेवोत्तमोपाय देहं मे वेंकटेश्वरः। सर्वत्र सर्वकालेषु मंगाम्बाजनीश्वरः। पालयन् मां सदा कर्म साफलयं नाः प्रयच्छतु। सर्वत्र सर्वकालेषु मंगाम्बाजनीश्वरः। पालयन् मां सदा कर्म साफलयं नाः प्रयच्छतु। यायतद्वज्रकवचमभेद्यं वेंकटे स्थितुः श्याम प्रतः। पटेन्नित्यं मृत्युं तार्ति निर्भयः। यायतद्वज्रकवचमभेद्यं वेंकटे स्थितुः श्यामं प्रतः। पठे नित्यं मृत्युं तरति निर्भयः। इति श्री वेंकटेश्वर वज्रकवच स्तोत्रं संपूर्णम्। मार्कण्डेयोवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेंकटेशाख्यां तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेंकटेशाख्यां तदेव कवचं मम। सहस्रशीर्षपुरुषो वेंकटेशशिरोवतु। प्राणेश प्राणनिलय प्राणं रक्षतु मे हरिः। सहस्रशीर्ष पुरुषो वेंकटेश शिरोवतु। प्राणेश प्राणनिलय प्राणान् रक्षतु मे हरिः। आकाशरात् सुतानाध आत्मानं मे सदावतु। देवदेवोत्तमोपाय देहं मे वेंकटेश्वरः। आकाशरात् सुतानाध आत्मानं मे सदावतु। देवदेवोत्तमोपाय देहं मे वेंकटेश्वरः। सर्वत्र सर्वकालेषु मंगाम्बाजनीश्वरः। पालयन् मां सदा कर्म साफलयं नाः प्रयच्छतु। सर्वत्र सर्वकालेषु मंगाम्बाजनीश्वरः। पालयन् मां सदा कर्म साफलयं नाः प्रयच्छतु। यायतद्वज्रकवचमभेद्यं वेंकटे स्थितुः श्याम प्रतः। पटेन्नित्यं मृत्युं तार्ति निर्भयः। यायतद्वज्रकवचमभेद्यं वेंकटे स्थितुः श्यामं प्रतः।
पाठे नित्यं मृत्युं तरति निर्भयाः। इति श्री वेंकटेश्वर वज्रकवच स्तोत्रं संपूर्णम्। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेंकटेशाख्यां तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेंकटेशाख्यां तदेव कवचं मम। सहस्रशीर्ष पुरुषो वेंकटेश शिरोवतु प्राणेश प्राणनिलय प्राणं रक्षतु मे हरिः। सहस्रशीर्ष पुरुषो वेंकटेश शिरोवतु प्राणेश प्राणनिलय प्राणान् रक्षतु मे हरिः। आकाशरात् सुतानाद आत्मानं मे सदावतु देवदेवोत्तमोपाय देहं मे वेंकटेश्वरः। आकाशरात् सुतानाद आत्मानं मे सदावतु देवदेवोत्तमोपाय देहं मे वेंकटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयम् नाः प्रयच्छतु। सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयम् नाः प्रयच्छतु। यायतद्वज्रकवचमभेद्यम् वेंकटे स्थितुः श्याम प्रतः पटे नित्यं मृत्युं तार्ति निर्भयः। यायतद्वज्रकवचमभेद्यम् वेंकटे स्थितुः श्यामं प्रतः पटे नित्यं मृत्युं तरति निर्भयः। इति श्री वेंकटेश्वर वज्रकवच स्तोत्रं संपूर्णम्। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेंकटेशाख्यां तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेंकटेशाख्यां तदेव कवचं मम। सहस्रशीर्ष पुरुषो वेंकटेश शिरोवतु प्राणेश प्राणनिलय प्राणं रक्षतु मे हरिः। सहस्रशीर्ष पुरुषो वेंकटेश शिरोवतु प्राणेश प्राणनिलय
प्राणान् रक्षतु मे हरिः। आकाशरात् सुतानाध आत्मानं मे सदावतु। देवदेवोत्तमोपाय देहं मे वेङ्कटेश्वरः। आकाशरात् सुतानाध आत्मानं मे सदावतु। देवदेवोत्तमोपाय देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः। पालयन् मां सदा कर्म साफलयं नः प्रयच्छतु। सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः। पालयन् मां सदा कर्म साफलयं नः प्रयच्छतु। यायतद्वज्रकवचमभेद्यं वेङ्कटे स्थितुः श्यामप्रतः। पटेन्नित्यं मृत्युं तार्ति निर्भयः। यायतद्वज्रकवचमभेद्यं वेङ्कटे स्थितुः श्यामं प्रतः। पठे नित्यं मृत्युं तरति निर्भयः। इति श्री वेङ्कटेश्वर वज्रकवचस्तोत्रं सम्पूर्णम्। मार्कण्डेयोवाच। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम। सहस्रशीर्षपुरुषो वेङ्कटेशशिरोवतु। प्राणेशः प्राणनिलयः प्राणं रक्षतु मे हरिः। सहस्रशीर्ष पुरुषो वेङ्कटेशशिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशरात् सुतानाध आत्मानं मे सदावतु। देवदेवोत्तमोपाय देहं मे वेङ्कटेश्वरः। आकाशरात् सुतानाध आत्मानं मे सदावतु। देवदेवोत्तमोपाय देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः। पालयन् मां सदा कर्म साफलयं नः प्रयच्छतु। सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः। पालयन् मां सदा कर्म साफलयं नः प्रयच्छतु। यायतद्वज्रकवचमभेद्यं वेङ्कटे स्थितुः श्यामप्रतः। पटेन्नित्यं मृत्युं तार्ति निर्भयः। यायतद्वज्रकवचमभेद्यं
स्थितुः श्यामं प्रतः पठे नित्यं मृत्युं तरति निर्भयः इति श्री वेंकटेश्वर वज्रकवच स्तोत्रं संपूर्णम्। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेंकटेशाख्यां तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेंकटेशाख्यां तदेव कवचं मम। सहस्रशीर्ष पुरुषो वेंकटेश शिरोवतु प्राणेश प्राणनिलय प्राणं रक्षतु मे हरिः। सहस्रशीर्ष पुरुषो वेंकटेश शिरोवतु प्राणेश प्राणनिलय प्राणान् रक्षतु मे हरिः। आकाशरात् सुतानाद आत्मानं मे सदावतु देवदेवोत्तमोपाय देहं मे वेंकटेश्वरः। आकाशरात् सुतानाद आत्मानं मे सदावतु देवदेवोत्तमोपाय देहं मे वेंकटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयम् नाः प्रयच्छतु। सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयम् नाः प्रयच्छतु। यायतद्वज्रकवचमभेद्यम् वेंकटे स्थितुः श्याम प्रतः पठे नित्यं मृत्युं तार्ति निर्भयः। यायतद्वज्रकवचमभेद्यं वेंकटे स्थितुः श्यामं प्रतः पठे नित्यं मृत्युं तरति निर्भयः। इति श्री वेंकटेश्वर वज्रकवच स्तोत्रं संपूर्णम्। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेंकटेशाख्यां तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेंकटेशाख्यां तदेव कवचं मम। सहस्रशीर्ष पुरुषो वेंकटेश शिरोवतु प्राणेश प्राणनिलय प्राणं रक्षतु मे हरिः। सहस्रशीर्ष पुरुषो वेंकटेश शिरोवतु
प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशरात् सुतानाद आत्मानं मे सदावतु। देवदेवोत्तमोपाय देहं मे वेङ्कटेश्वरः। आकाशरात् सुतानाद आत्मानं मे सदावतु। देवदेवोत्तमोपाय देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः। पालयन् मां सदा कर्म साफलयं नः प्रयच्छतु। सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः। पालयन् मां सदा कर्म साफलयं नः प्रयच्छतु। यायतद्वज्रकवचमभेद्यं वेङ्कटे स्थितुः श्यामप्रतः। पटेन्नित्यं मृत्युं तार्ति निर्भयः। यायतद्वज्रकवचमभेद्यं वेङ्कटे स्थितुः श्यामं प्रतः। पठे नित्यं मृत्युं तरति निर्भयः। इति श्री वेङ्कटेश्वर वज्रकवच स्तोत्रं सम्पूर्णम्। मार्कण्डेयोवाच। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम। सहस्रशीर्षपुरुषो वेङ्कटेशशिरोवतु। प्राणेशः प्राणनिलयः प्राणं रक्षतु मे हरिः। सहस्रशीर्ष पुरुषो वेङ्कटेशशिरोवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशरात् सुतानाद आत्मानं मे सदावतु। देवदेवोत्तमोपाय देहं मे वेङ्कटेश्वरः। आकाशरात् सुतानाद आत्मानं मे सदावतु। देवदेवोत्तमोपाय देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः। पालयन् मां सदा कर्म साफलयं नः प्रयच्छतु। सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः। पालयन् मां सदा कर्म साफलयं नः प्रयच्छतु। यायतद्वज्रकवचमभेद्यं वेङ्कटे स्थितुः श्यामप्रतः। पटेन्नित्यं मृत्युं तार्ति निर्भयः।
यायतद्वज्रकवचमभेद्यम् वेङ्कटेस्थितुः श्यामं प्रतः पठे नित्यं मृत्युं तरति निर्भयाः इति श्री वेङ्कटेश्वर वज्रकवचस्तोत्रं सम्पूर्णम्। मार्कण्डेयोवाच नारायणं परब्रह्मा सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम। नारायणं परब्रह्मा सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम। सहस्रशीर्षपुरुषो वेङ्कटेशशिरोवतु प्राणेशः प्राणनिलय प्राणं रक्षतु मे हरिः। सहस्रशीर्षपुरुषो वेङ्कटेशशिरोवतु प्राणेशः प्राणनिलय प्राणान् रक्षतु मे हरिः। आकाशरात् सुतानाद आत्मानं मे सदावतु देवदेवोत्तमोपाय देहं मे वेङ्कटेश्वरः। आकाशरात् सुतानाद आत्मानं मे सदावतु देवदेवोत्तमोपाय देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयम् नाः प्रयच्छतु। सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयम् नाः प्रयच्छतु। यायतद्वज्रकवचमभेद्यम् वेङ्कटेस्थितुः श्यामप्रतः पठे नित्यं मृत्युं तार्ति निर्भयः। यायतद्वज्रकवचमभेद्यम् वेङ्कटेस्थितुः श्यामं प्रतः पठे नित्यं मृत्युं तरति निर्भयाः इति श्री वेङ्कटेश्वर वज्रकवचस्तोत्रं सम्पूर्णम्। मार्कण्डेय उवाच नारायणं परब्रह्मा सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम। नारायणं परब्रह्मा सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम। सहस्रशीर्षपुरुषो वेङ्कटेशशिरोवतु प्राणेशः प्राणनिलय प्राणं रक्षतु मे हरिः। सहस्रशीर्षपुरुषो
वेंकटेशिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशरात् सुतानाद आत्मानं मे सदावतु देवदेवोत्तमोपाय देहं मे वेंकटेश्वरः। आकाशरात् सुतानाद आत्मानं मे सदावतु देवदेवोत्तमोपाय देहं मे वेंकटेश्वरः। सर्वत्र सर्वकालेषु मंगाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयम् नः प्रयच्छतु। सर्वत्र सर्वकालेषु मंगाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयम् नः प्रयच्छतु। यायतद्वज्रकवचमभेद्यं वेंकटेस्थितुः श्यामप्रतः पटे नित्यं मृत्युं तार्ति निर्भयः। यायतद्वज्रकवचमभेद्यं वेंकटेस्थितुः श्यामं प्रतः पठे नित्यं मृत्युं तरति निर्भयः। इति श्री वेंकटेश्वर वज्रकवच स्तोत्रं संपूर्णम्। मार्कण्डेयोवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेंकटेशाख्यां तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेंकटेशाख्यां तदेव कवचं मम। सहस्रशीर्षपुरुषो वेंकटेशशिरोवतु प्राणेशः प्राणनिलयः प्राणं रक्षतु मे हरिः। सहस्रशीर्ष पुरुषो वेंकटेशशिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशरात् सुतानाद आत्मानं मे सदावतु देवदेवोत्तमोपाय देहं मे वेंकटेश्वरः। आकाशरात् सुतानाद आत्मानं मे सदावतु देवदेवोत्तमोपाय देहं मे वेंकटेश्वरः। सर्वत्र सर्वकालेषु मंगाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयम् नः प्रयच्छतु। सर्वत्र सर्वकालेषु मंगाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयम् नः प्रयच्छतु। यायतद्वज्रकवचमभेद्यं वेंकटेस्थितुः श्यामप्रतः
पटे नित्यं मृत्युं तार्ति निर्भयः याय तद्वज्रकवचमभेद्यं वेङ्कटे स्थितुः श्यामं प्रतः पटे नित्यं मृत्युं तरति निर्भयः इति श्री वेंकटेश्वर वज्र कवच स्तोत्रम् संपूर्णम्। मार्कण्डेय उवाच नारायणं परब्रह्मा सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम। नारायणं परब्रह्मा सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम। सहस्रशीर्ष पुरुषो वेंकटेश शिरोवतु प्राणेश प्राणनिलय प्राणं रक्षतु मे हरिः। सहस्रशीर्ष पुरुषो वेंकटेश शिरोवतु प्राणेश प्राणनिलय प्राणान् रक्षतु मे हरिः। आकाशरात् सुतानाद आत्मानं मे सदावतु देवदेवोत्तमोपाय देहं मे वेङ्कटेश्वरः। आकाशरात् सुतानाद आत्मानं मे सदावतु देवदेवोत्तमोपाय देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयम् नः प्रयच्छतु। सर्वत्र सर्वकालेषु मङ्गाम्बाजनीश्वरः पालयन् मां सदा कर्म साफलयम् नः प्रयच्छतु। यायतद्वज्रकवचमभेद्यम् वेंकटे स्थितुः श्याम प्रतः पटे नित्यं मृत्युं तार्ति निर्भयः याय तद्वज्रकवचमभेद्यं वेंकटे स्थितुः श्यामं प्रतः पटे नित्यं मृत्युं तरति निर्भयः इति श्री वेंकटेश्वर वज्र कवच स्तोत्रम् संपूर्णम्।